जय श्री कृष्ण. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ दशमोऽध्यायः. श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः. यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया. न मे विदुस्सुरगणा प्रभवन्न महर्षयः. अहमादिर्हि देवानं महर्षीणां च सर्वशः. यो मामजमनादिं च वेत्ति लोकमहेश्वरम्. सम्मूढः समर्थेषु सर्वपापे प्रमुच्यते. बुद्धिर्ज्ञानमं सम्मोह क्षमा सत्यं दमश्चमः. सुखं दुःखं भवो भावो भयं चाभयमेव च. अहिंसा समता तुष्टिस्तपोदानं यशो यशः. भवन्ति भावभूतानां मत्त एव पृथग्विधाः. महर्षयः सप्तं पूर्वे चत्वारो मनवस्तथा. मद्भावा मानसा जाता येषां लोक इमां प्रजाः. एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः. सोऽविकम्पेन योगेन युज्यते नात्र संशयः. अहं सर्वस्य प्रभवो मतः सर्वं प्रवर्तते. इति मत्वा भजन्ते मां बुधा भावसमन्विताः. मच्चित्ता मद्गतप्राणा बोधयन्त परस्परं. कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च. तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं. ददामि बुद्धियोगं तं येन मामुपयान्ति ते. तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता. अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान्. पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम्. अहुस्त्वां ऋषयः सर्वे देवर्षिनारदस्तथा. असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे. सर्वमेतदृतं मन्ये यन्मामं वदसि केशव. न हि ते भवन्त्यव्यक्तिमं विदुर्देवा न दानवाः. स्वयमेवात्मनात्मानं वेत्तं त्वं पुरुषोत्तम. भूतभावन भूतेश देवदेव जगत्पते. वक्तुर्महर्षस्य शेषेण दिव्याह्यात्मविभूतयः. याभिर्विभूतिर्भिलोकान् इस्मस्त्वं व्याप्य तिष्ठसि. कथं विद्यामहं योगिस्त्वां सदा परिचिन्तयन्. केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया. विस्तरेणात्मनो योगं विभूतिं च जनार्दन. भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्. श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः. प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे. अहमात्मा गुडाकेश सर्वभूताशयस्थितः. अहमादिश्च मध्यं च भूतानात्मन्त एव च. आदित्यानमहं विष्णुर्ज्योतिषां रविरंशुमान्. मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि. वेदानां सामवेदोऽस्मि देवानास्मि वासवः. इन्द्रियाणां मनश्चास्मि भूतानास्मसि चेतना. रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां. वसूनां पावकश्चास्मि मेरुशिखरिणामहं. पुरोदसां च मुख्यं वां विद्धि पार्थ बृहस्पतिं.
सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानं च जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां च चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधु प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानं कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनपवतामस्मि रामः शस्त्रभृतामहं जषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मद्यं चैवाहमर्जुन अध्यात्मविद्याविद्यानं वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो दाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्च श्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहस्ताम तथा सान्मां गायत्रीं छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्युतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं वतामहम् ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम्यप्यहं व्यासं कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानवतामहं यश्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्त्यान्मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमस्त्वं श्रीमधुर्जितमेव वा तदेवावगच्छत्वं मम तेजोश संभवम् अथवा बहुनेतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः श्रीकृष्णार्पणमस्तु दादा